శ్రీ జగన్నాథ సహస్రనామ. ఓం శ్రీ జగన్నాథాయ నమో నమః. చతుర్భుజో జగన్నాథః కంఠశోభిత కౌస్తుభః పద్మనాభో వేదగర్భశ్చంద్రసూర్య విలోచనః జగన్నాథో లోకనాథో నీలాద్రీశः పరో హరిః దీనబంధుర్దయా సింధుః కృపాలుః జనరక్షకः. శ్రీ జగన్నాథ సహస్రనామ స్తోత్రం. కంబుపాణిః చక్రపాణిః పద్మనాభో నరోత్తమః జగతాం పాలకో వ్యాపీ సర్వవ్యాపీ సురేశ్వరः లోకరాజో దేవరాజः శక్రో భూపశ్చ భూపతిः నీలాద్రిపతినాథశ్చ అనంతः పురుషోత్తమः తార్చోధ్యాయः కల్పతరుః విమలా ప్రీతివర్ధనः బలభద్రో వాసుదేవో మాధవో మధుసూదనः. శ్రీ జగన్నాథ సహస్రనామ స్తోత్రం. దైత్యారిః పుండరీకాక్షో వనమాలి బలప్రియః బ్రహ్మ విష్ణు వృష్ణివంశో మురారిః కృష్ణకేశవः శ్రీరామः సచ్చిదానందో గోవిందः పరమేశ్వరः విష్ణుర్జిష్ణుర్మహావిష్ణుర్ ప్రభవిష్ణుర్మహేశ్వరः. శ్రీ జగన్నాథ సహస్రనామ స్తోత్రం. లోకకర్త జగన్నాథో మహాకర్త మహాయశాః మహర్షి కపిలాచార్యో లోకచారీ సురో హరిః ఆత్మా చ జీవపాలాశ్చ శూరः సంసారపాలకः ఏకో నైకో మమ ప్రియో బ్రహ్మవాది మహేశ్వరः ద్విభుజశ్చ చతుర్బాహు చతబాహు సహస్రకः పద్మపత్ర విశాలాచ పద్మగర్భः పరో హరిః పద్మహస్తో దేవపాలో దైత్యారి దైత్యనాశనः చతుర్మూర్తి చతుర్బాహు చతురానన సేవితः పద్మహస్తశ్చక్రపాణిః శంఖహస్తో గదాధరः మహావైకుంఠవాసీ చ లక్ష్మీ ప్రీతికరः సదా విశ్వనాథः ప్రీతిదశ్చ సర్వదేవ ప్రియంకరः విశ్వవ్యాపీ దారురూపశ్చంద్రసూర్య విలోచనः गुप्तगङ्गगोपालिब्धिश्च तुलसी प्रीतिवर्धनः जगदीशः श्रीनिवासः श्रीपतिः श्रीगदाग्रजः सरस्वती मूलाधारः श्रीवत्सः श्रीदयानिधिः प्रजापतिः भृगुर्पतिर्भार्गवो नीलसुन्दरः योगमाया गुणारूपो जगदोनीश्वरो हरिः आदित्यः प्रलयोद्वारी आदौ संसारपालकः कृपाविष्टः पद्मपाणिर्मूर्तिर्जगदाश्रयः पद्मनाभो निराकारः निर्लिप्तः पुरुषोत्तमः कृपाहरः जगद्वापी श्रीकरः शङ्खशोभितः समुद्रकोटिगम्भीरो देवता प्रीतिदः सदा सुरपतिर्भूतप्रतिर्ब्रह्मचारी पुरन्दरः आकाशवायुमूर्तिश्च ब्रह्ममूर्तिर्जले स्थितः ब्रह्मा विष्णुदृष्टिपालः परमोऽमृतदायकः परमानन्दसम्पूर्णः पुण्यदेवः परायणः धनी च धनदाता च धनगर्भो महेश्वरः पाशपाणिः सर्वजीवः सर्वसंसाररक्षकः देवकर्ता ब्रह्मकर्ता वसिष्ठो ब्रह्मपालकः जगत्पतिः सुराचार्यो जगद्वापी जितेन्द्रियः महामूर्तिर्विश्वमूर्तिर्महाबुद्धिर्पराक्रमः सर्वबीजार्थचारी च द्रष्टा वेदपतिः सता सर्वजीवस्य जीवश्च गोपतिर्मरुतां मतिः मनोबुद्धिरहङ्कारा कामादिक्रोधनाशनः कामदेवः कामपालः कामाङ्गः कामवल्लभः शत्रुनाशी कृपासिन्धः कृपालुः परमेश्वरः देवत्राता देवमाता भ्राता बन्धुः पिता सखा बालवृद्धस्तनुरूपो विश्वकर्मा बलो बलः अनेकमूर्तिः सततं सत्यवादी सतां गतिः लोकब्रह्म बृहद् ब्रह्म स्थूलब्रह्म सुरेश्वरः जगद्व्यापी सदाचारी सर्वभूतश्च भूपतिः दुर्गपालः चेत्रनाथो रतीशो रतिनायकः बली विश्वबलाचारी बलदो बलिवामनः दरह्रासः शरश्चन्द्रः परमः परपालकः अकारादिमकारान्तो मध्योकारः स्वरूपदृक् स्तुतिस्थायी सोमपाश्च स्वाहाकारः स्वधारकः मत्स्यकूर्मो वराहश्च नरसिंहश्च वामनः परशुरामो महावीर्यो रामो दशरथात्मजः देवकी नंदनः श्रेष्ठो नृहरि नरपालकः वनमाली देहधारी पद्ममाली विभूषणः मल्लिकामालधारी च जाति यूति प्रियः सदा बृहत् पिता महापिता ब्राह्मणो ब्राह्मणप्रियः
कल्पराजः खगपतिर्देवेशो देववल्लभः परमात्मा बलो राज्ञां माङ्गल्यं सर्वमङ्गलः सर्वबलो देहधारी राज्ञां च बलदायकः नानापक्षिपतङ्गानां पावनः परिपालकः बृन्दावनविहारी च नित्यस्थलविहारकः क्षेत्रपालो मानवश्च भुवनो भवपालकः सत्त्वं रजस्तमो बुद्धिरहङ्कारपरोऽपि च आकाशङ्गः रविः सोमो धरित्री धरणीधरः निश्चिन्तो योगिनिन्द्रश्च कृपालुः देहधारकः सहस्रशीर्षो श्रीविष्णुर्नित्यो जिष्णुर्निरालयः कर्ता हर्ता च दाता च सत्यदीक्षादिपालकः कमलाक्षः स्वयंभूतः कृष्णवर्णो वनप्रियः कल्पद्रुमः पादपारिः कल्पकारी स्वयं हरिः देवानां च गुरुः सर्वदेवरूपो नमस्कृतः निगमागमचारी च कृष्णगम्यः स्वयं यशः नारायणो नराणां च लोकानां प्रभुत्तमः जीवानां परमात्मा च जगद्वन्द्वः परो यमः भूतावासो परोच्च सर्ववासी चराश्रयः भागरथी भवमृत्युः परिस्थितः संसारप्रणयी प्रीतः संसाररक्षकः सदा नानावर्णधरो देवो नानापुष्पविभूषणः नन्दध्वजो ब्रह्मरूपो गिरिवासी गणाधिपः मायाधरो वर्णधारी योगीशः श्रीधरो हरिः महाज्योतिर्महावीर्यो बलवांश्च बलोद्भवः भूतकृद्भवनो देवो ब्रह्मचारी सुराधिपः सरस्वती सुराचार्यः सुरदेवः सुरेश्वरः अष्टमूर्तिर्धरो रुद्र इच्छामूर्तिर्पराक्रमः महानागपतिश्चैव पुण्यकर्मा तपश्चरः दिनपो दीनपालश्च दिव्यसिंहो दिवाकरः अनभोक्ता सभोक्ता च हविर्भोक्ता परोपरः मंत्रदो ज्ञानदाता च सर्वदाता परो हरिः परद्रिः परधर्मा च सर्वधर्म नमस्कृतः क्षमादश्च दयादश्च सत्यदः सत्यपालकः कंसारिः केशिनाशी च नाशनो दुष्टनाशनः पाण्डवप्रीतिदश्चैव परमः परपालकः जगद्वाता जगत्कर्ता गोपगोवत्सपालकः सनातनो महाब्रह्मफलदः कर्मचारिणां परमः परमानन्द परद्रिः परमेश्वरः शरणं सर्वलोकानां सर्वशास्त्रपरिग्रहः धर्मकीर्तिर्महाधर्मो धर्मात्मा धर्मबन्धवः मनः कर्ता महाबुद्धिर्महामहिमदायकः भूर्भुवः स्वो महामूर्तिः भीमो भीमपराक्रमः पत्यभूतात्मको देवः पत्यमूर्तिः परात्परः विश्वाकारो विश्वगर्भः सुरामन्दो सुरेश्वरः भुवनेशः सर्वव्यापी भवेशः भवपालकः दर्शनीयश्चतुर्वेदः शुभांगो लोकदर्शनः श्यामलः शान्तमूर्तिश्च सुशान्तश्चतुरोत्तमः सामप्रीतिश्च ऋक्प्रीतिर्युजुषो वर्णप्रियः श्यामचंद्र चतुर्बाहुश्चतुर्गतिः महाज्योतिर्महामूर्तिर्महाधामा महेश्वरः अगस्तिर्वरदाता च सर्वदेव पितामहः प्रह्लादस्य प्रीतिकरो दुवादिमानतारकः मंडितः सुतनुर्दाता साधु भुक्ति प्रदायकः ओंकारश्च परब्रह्म ओं निरालंबनो हरिः सद्गते परमो हंसो जीवात्मा जननायकः मनश्चिन्तश्चित्तहारी मनोज्ञ चापधारकः ब्राह्मणो ब्रह्मजाति नामीन्द्रियाणां गति प्रभुः त्रिपादा दूर्ध्रुव संभूतो विराट चैव सुरेश्वरः परात्परः परः पादः पद्मस्थः कमलासनः नाना संदेह विषयस्तत्त्वज्ञानाभिनिवृतः सर्वज्ञश्च जगद्वन्द्वुर्दुर्मनोज ज्ञातकारकः मुखसम्भूत विप्रस्तु वाहसम्भूतराजकः ऊरो वैश्य पदो भूतः शूद्रो नित्योपनित्यकः ज्ञानी मानी वर्णदश्च सर्वतः सर्वभूषितः अनादिवर्णसन्देहो नानाकर्मोपरिस्थितः शुद्धादिधर्मसन्देहो ब्रह्मदेह स्मिताननः शम्भारिर्वेदपतिः सुकृतः सत्त्ववर्धनः सकलं सर्वभूतानां सर्वदाता जगन्मयः सर्वभूतिर्हितैषी च सर्वप्राणिहिते रतः सर्वदा देहधारी च बटुगः सदा सर्वकर्मविदाता च ज्ञानदः करुणात्मकः पुण्यसम्पत्तिदाता च कर्ता हर्ता तथैव च सदा नीलाद्रिवासी च नाथस्यश्च पुरन्दरः नरो नारायणो देवो निर्मलो निरुपद्रवः ब्रह्मशम्भुः सुरेश्वरश्रेष्ठः कम्बुपाणिर्बलोऽर्जुनः जगद्वाता चिरायुश्च गोविन्दो गोपवल्लभः देवो देवो महाब्रह्म महाराजो महागतिः अनन्तो भूतनाथश्च अनन्तभूतसम्भवः
समुद्रपर्वतानां च गन्धर्वाणां तथाश्रयः श्रीकृष्णो देवकीपुत्रो मुरारिर्वेणुहस्तकः जगत्साये जगद्वापि सर्वसंसारभूतितः रत्नगर्भो रत्नहस्तो रत्नाकरसुतापतिः कन्दर्परक्षाकारी च कामदेवपितामहः कोटिभास्कर संज्योतिः कोटिचन्द्रसुशीतलः कोटिकन्दर्पलावण्यः काममूर्तिर्बृहत् तपः मथुरापुरवासी च द्वारिको द्वारिकापतिः वसन्तऋतुनाथश्च माधवः प्रीतिदः सदा श्यामबन्धुर्घनश्यामो गणगणसमुद्यतिः अनन्तकल्पवासी च कल्पसाक्षी च कल्पकृत् सत्यनाथः सत्यचारी सत्यवादी सदा स्थितः चतुर्मूर्तिचतुर्बाहु चतुर्युगपतिर्भवः रामकृष्णो युगान्तश्च बलभद्रो बलो बली लक्ष्मीनारायणो देवः शालग्रामशिलाप्रभुः प्राणोपानः समानश्चोदानव्यानौ तथैव च पञ्चात्मा पञ्चतत्त्वं च शरणागतपालकः यत्किञ्चित् दृश्यते लोके तत्सर्वं जगदीश्वरः जगदीशो महद्ब्रह्म जगन्नाथाय ते नमः जगदीशो महद्ब्रह्म जगन्नाथाय ते नमः जगदीशो महद्ब्रह्म जगन्नाथाय ते नमः इति श्रीजगन्नाथसहस्रनामस्तोत्रम्।